केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्टाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोषिकाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तो बुद्धिशास्त्रः येते वम्बालकः येते शामविरोधेन ब्रह्म कर्मसमारभे एतु ॐ भूः भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ चतुर्वे एम्बर्कोजवसितिमहिति योजनः प्रसर्य अतो मा भोज्यतीरसमुद्रं ब्रह्म भूर्भुवस्रं त्रिभुवदाग्नेमुहूर्तेत्यर्थम् सुपेदोवने विद्यामुहूर्ते श्रीमहाविष्णोराज्ञे वर्तमानस्य अद्य ब्रह्मणः विजयवरार्धे श्वेतवराहकल्पैवसमुद्रे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्रीसार्वजनीनामन्वत्तरे दक्षिणायन महापुण्यकाले हेमन्तऋतौ मार्गशीर्षमासे शुभपक्षे शुभदिनौ शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं विशेषणविशिष्टायाम् अस्यां दुर्दिवसमानं श्रीमान् श्रीमतः गोत्रस्य नामस्य गौतमस्य गोत्रस्य गौतमस्य गोत्रस्य भोगी भजङ्गमतामाचलनामस्य तथा कुटुम्बानां काश्यपस्य गोत्रस्य दुर्गफणिकुमार शर्मा नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य हरेन्द्रगौड नामस्य सह कुटुम्बानां चिरकुनोलगोत्रस्य महिपाल रेड्डी नामस्य सह कुटुम्बानां कुडकलगोत्रस्य लक्ष्मण नामस्य सह कुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरदीप नामस्य सह कुटुम्बानां साङ्ख्यानगोत्रस्य श्रीशैल नामस्य विजयलक्ष्मी नामस्य श्रीकांत नामस्य अनूषा नामस्य वर्णिका नामस्य श्रीनाथ नामस्य श्रवंती नामस्य साहस नामस्य सह कुटुम्बानां सुपर्णसगोत्रस्य चंद्रमूर्ति नामस्य उत्तराषाढ नक्षत्रः वैशाली नामस्य अश्विनी नक्षत्रः सह कुटुम्बानां कौण्डिन्यगोत्रस्य कनकराज नामस्य सीता नामस्य प्रत्येक नामस्य साई रक्षिता नामस्य सह कुटुम्बानां उपनयनगोत्रस्य अशोक्य नामस्य रूपाणी नामस्य कौशिक नामस्य चोराल नामस्य सह कुटुम्बानां वसिष्ठ महर्षिगोत्रस्य साई दिनेश नामस्य श्रावणी नामस्य श्रीहा नामस्य सह कुटुम्बानां कश्यप गोत्रस्य मुकेश इति नामस्य शौर्य नामस्य विकास नामस्य अभिषेक नामस्य सह कुटुम्बानां कश्यप गोत्रस्य मुकेश इति नामस्य सोनी नामस्य विकास नामस्य अभिषेक नामस्य सह कुटुम्बानां दक्षिण महामुनिगोत्रस्य शंकर नामस्य लक्ष्मीदेव नामस्य मनोहर नामस्य भानुतेज नामस्य धीर नामस्य गौतम नामस्य सह कुटुम्बानां मातृसोदरस्य सूर्यनारायणमूर्ति नामस्य करुणश्री नामस्य सह कुटुम्बानां गौतमगोत्रस्य अभिषेक शर्मा नामस्य श्रीलक्ष्मी नामस्य साईकिरण शर्मा नामस्य प्रियांका नामस्य आयुष्मान नामस्य सह कुटुम्बानां पैपालगोत्रस्य बाबूरा नामस्य शिवकुमारी नामस्य कृष्णकिरण नामस्य विनय कार्तिक नामस्य जीवकुमारी नामस्य या नामस्य गोविता नामस्य सह कुटुम्बानां बालगोत्रस्य वेंकटरमणानिधि नामस्य श्रीदेवी नामस्य साई मनस्वी नामस्य साई महोदय नामस्य सह कुटुम्बानां गौतमगोत्रस्य पट्टाभि रामाचार्य नामस्य भरय नक्षत्र माधव नामस्य पूर्वाषाढ नक्षत्र सह कुटुम्बानां बालगोत्रस्य रविचंद्र नामस्य आश्लेष नक्षत्र रामानुज नामस्य विशाख नक्षत्र सह कुटुम्बानां मातृगोत्रस्य एम वंशनस्य प्रकाशा नक्षत्र लक्ष्मी विद्यानंदस्य गोपा नक्षत्र लक्ष्मी प्रज्ञान चतुर्दशा नक्षत्र सह कुटुम्बानां जगदाभरणगोत्रस्य वेंकटरमणमूर्ति नामस्य अरुणानंदस्य पद्मनाभस्य सह कुटुम्बानां रामानन्दगोत्रस्य संदीप नामस्य श्रावणी नामस्य श्रेयांसाई नामस्य सह कुटुम्बानां उपनयनगोत्रस्य शिवशंकर रेड्डी नामस्य जोषा नामस्य साई ईशिता नामस्य अभिनव नामस्य सह कुटुम्बानां सनातनगोत्रस्य किशन नामस्य उमादेव नामस्य सत्यप्रकाश नामस्य चैतन्य नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रताप नामस्य रुक्मिणी नामस्य राघवेन्द्र नामस्य सतीश नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य शशांक नामस्य रम्या नामस्य बालचतुर्वेदी नामस्य वीरत्रिपुरश्री नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य बालदत्ति नामस्य सलवणी नामस्य हरिदासत्पति नामस्य हरत्रिकत्व नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य पल्लवी नामस्य शङ्कुका नामस्य शतादृत् नामस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीप नामस्य पद्मावती नामस्य वसन्ती नामस्य बालामहेश नामस्य सह कुटुम्बानां बालकुलगोत्रस्य महेन्द्र रेड्डी नामस्य गीता नामस्य ऋषिक रेड्डी नामस्य सह कुटुम्बानां धनानन्दगोत्रस्य
शिवगोत्रस्य अशोकचरणस्य लक्ष्मीवाणस्य संतोषकुमारस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां वरिष्ठमहाराजगोत्रस्य किरणकुमारनन्दस्य प्रिय अंकानन्दस्य दीक्षितानन्दस्य जयरामनन्दस्य सहकुटुम्बानां चातुर्यगोत्रस्य रमादासनन्दस्य रेणुकादेवीनन्दस्य लावण्यनन्दस्य चिरञ्जीवीनन्दस्य सहकुटुम्बानां चरकुनगोत्रस्य वेणुगोपालरेड्डिनन्दस्य महादेवीनन्दस्य हर्षवर्धनरेड्डिनन्दस्य हरिवर्धनरेड्डिनन्दस्य सहकुटुम्बानां बन्धुगोत्रस्य सुरेशनन्दस्य सन्ध्यानन्दस्य स्फूर्तिनन्दस्य समीक्षानन्दस्य प्रभाकरनन्दस्य लक्ष्मीनन्दस्य सतीशनन्दस्य सहकुटुम्बानां शिवगोत्रस्य गणेशनन्दस्य गीतानन्दस्य गायत्रीनन्दस्य दाक्षायनन्दस्य सहकुटुम्बानां पशुप्लेटिगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य अरविन्दकुमारनन्दस्य सुनीतानन्दस्य सहर्षनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अनन्तरशिवगोत्रस्य श्रीनिवासनन्दस्य मञ्जुलानन्दस्य साईकृष्णानन्दस्य अखिलानन्दस्य सहकुटुम्बानां काश्यपरशोधस्य निखिलनन्दस्य अनूषानन्दस्य श्रियानन्दस्य सहकुटुम्बानां मुत्यम्मेटगोत्रस्य सरोजिनीबाईनन्दस्य भाग्यानन्दस्य श्रीनिवासनन्दस्य कवितानन्दस्य सिद्धार्थनन्दस्य सहस्रानन्दस्य सहकुटुम्बानां सोमराजगोत्रस्य इन्दिरानन्दस्य मोहन शिवकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां अक्षरगोत्रस्य भानुशंकर नायडू नन्दस्य अनीता नायडू नन्दस्य रवि आनंद नायडू नन्दस्य अनीशा नायडू नन्दस्य सहकुटुम्बानां शिवगोत्रस्य शंकरानन्दस्य शैलजानन्दस्य ओंकारनन्दस्य शिवानीनन्दस्य सहकुटुम्बानां शिवगोत्रस्य शंकरय्यानन्दस्य पद्मावतीनन्दस्य सहकुटुम्बानां शिवगोत्रस्य गंगाधरनन्दस्य माधवीनन्दस्य साईश्रयानन्दस्य सहकुटुम्बानां चंद्रकुलगोत्रस्य संतोषकुमारनन्दस्य अजितानन्दस्य वेंकटरमणानन्दस्य सहकुटुम्बानां वार्तुलसोदरस्य प्रभादेवीनन्दस्य साम्बशिवदीपकनन्दस्य शैलजानन्दस्य श्रुतीनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानां पडिकचलगोत्रस्य राघवेन्द्रनन्दस्य कल्याणनन्दस्य साईगीतानन्दस्य युवचनन्दस्य सहकुटुम्बानां जलकरगोत्रस्य जीलगौरगोत्रस्य पवनकुमारनन्दस्य पद्मावती किरणमयनन्दस्य सान्वीनन्दस्य सहकुटुम्बानां पालकुलगोत्रस्य प्रदीपमणिकनन्दस्य करुणानन्दस्य कर्णिकानन्दस्य सहकुटुम्बानां एरट्टवरस्य वेंकटरामनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां विपर्लगोत्रस्य पवनकुमार अपरानन्दस्य उत्तराषाढनक्षत्र अखिलानन्दस्य अश्विनीनक्षत्र नेत्रानन्दस्य नमस्नक्षत्र सहकुटुम्बानां विपर्लगोत्रस्य राजगोपाल अपरानन्दस्य शतभिषानक्षत्र लेखिनन्दस्य श्रवणनक्षत्र सवनन्दस्य उत्तराषाढनक्षत्र सहकुटुम्बानां मीनोलगोत्रस्य वेंकटसुब्बारेड्डिनन्दस्य संजीवकुमारनन्दस्य बालकोण्डारेड्डिनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य माच्युतरामनन्दस्य सुवर्णानन्दस्य संहितानन्दस्य चरितानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनानन्दस्य रेणुकानन्दस्य साईवृक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां चवरिगोत्रस्य महेशानन्दस्य विजयलक्ष्मीनन्दस्य विनयकुमारनन्दस्य विशानन्दस्य तन्विशानन्दस्य सहकुटुम्बानां जालकुलगोत्रस्य मोहनरेड्डिनन्दस्य वाणीनन्दस्य विश्वेशरेड्डिनन्दस्य सहकुटुम्बानां पीतलगोत्रस्य राकेशनन्दस्य सहकुटुम्बानां खेनकुलगोत्रस्य हरेशनन्दस्य नागराणीनन्दस्य मणीश्वरनन्दस्य सात्विकनन्दस्य मन्विक्नन्दस्य मनम्मानन्दस्य सहकुटुम्बानां विप्रशत्लगोत्रस्य विकासानन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानन्दस्य सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनन्दस्य कलावतीनन्दस्य सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनन्दस्य वाणीनन्दस्य रुदन्वर्मानन्दस्य लक्ष्मी श्रुतीनन्दस्य अय्यानन्दस्य सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटसोमराजनन्दस्य
शिल्पानन्दस्य दियानन्दस्य अर्जुनन्दस्य साकुटुम्बानन्दस्य रवीन्द्रनाथ रेड्डिनन्दस्य सुभाषिणीनन्दस्य निहारिका रेड्डिनन्दस्य कार्तिक रेड्डिनन्दस्य रामसुब्बा रेड्डिनन्दस्य नागलक्ष्मीनन्दस्य साकुटुम्बानां पण्डलवर्गस्य श्रीनिवास रेड्डिनन्दस्य स्वातिनन्दस्य आशिष रेड्डिनन्दस्य रेचलानन्दस्य नितेश रेड्डिनन्दस्य साकुटुम्बानां कौण्डलेश्वरस्य श्रीधरानन्दस्य हरितानन्दस्य सूरजनन्दस्य साकुटुम्बानां कश्यपगोत्रस्य अनुजनन्दस्य अभिषानन्दस्य साकुटुम्बानां कश्यपगोत्रस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विक्नन्दस्य मानसीनन्दस्य साकुटुम्बानां वसुकुलगोत्रस्य धनञ्जयनन्दस्य विजयलक्ष्मीनन्दस्य शान्तैनन्दस्य कलावतीनन्दस्य साकुटुम्बानां परकलगोत्रस्य वेङ्कटेशनन्दस्य प्रशान्तिनन्दस्य अभिनवनन्दस्य अविनाशनन्दस्य साकुटुम्बानां विषयगोत्रस्य रविकुमारनन्दस्य सुधा पूर्णिमानन्दस्य रोशिता श्रीनन्दस्य जाह्नवीश्रीनन्दस्य कुसुमानन्दस्य साकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलानन्दस्य नितीशनन्दस्य करणेशनन्दस्य साकुटुम्बानां पशुपुनोल्लभद्रस्य वेङ्कटरमणनन्दस्य रजनीकृष्णनन्दस्य साई तेजानन्दस्य साकुटुम्बानां वसिष्ठगोत्रस्य वसिष्ठगोत्रस्य उदयकानन्दस्य संगीतानन्दस्य अंकितनन्दस्य कृतिकानन्दस्य सुरेखानन्दस्य सहकुटुम्बानां कश्यपगोत्रस्य लक्ष्मीकुमारनन्दस्य सतीशनन्दस्य दुर्गा ललितानन्दस्य साकुटुम्बानां चरुकुलवर्गस्य नरसिंहारेड्डिनन्दस्य कल्पनारेड्डिनन्दस्य मणिशरण्यरेड्डिनन्दस्य कृष्णारेड्डिनन्दस्य प्रमीलारेड्डिनन्दस्य साकुटुम्बानां कुलसलवर्गस्य अभिषेकनन्दस्य रेणुकानन्दस्य अदित्रिनन्दस्य रेयांशनन्दस्य साकुटुम्बानां पाण्डवलोकपुत्रस्य दशरथनन्दस्य चन्द्रकलानन्दस्य राजेशनन्दस्य अर्चनानन्दस्य इतिका इष्टविनन्दस्य महितानन्दस्य साकुटुम्बानां तावेलगोत्रस्य वेङ्कटरमणनन्दस्य यामिनी सुन्दरानन्दस्य लोकेश्वरी महानन्दस्य जयशूरप्रमानन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य सत्तुसानन्दस्य उमानन्दस्य विनायकनन्दस्य सहकुटुम्बानां गौरमेल्लगोत्रस्य परशुरामरेड्डिनन्दस्य संगीतानन्दस्य सञ्जनानन्दस्य रुदनानन्दस्य सहकुटुम्बानां शिवगोत्रस्य सदानन्दस्य सुजातानन्दस्य शालिनन्दस्य गीतानन्दस्य विघ्नेश्वरनन्दस्य सहकुटुम्बानां मरिचन्द्रगोत्रस्य प्रवीणकुमारनन्दस्य रानी दुर्गादेवीनन्दस्य केतन वेङ्कटरामसायनन्दस्य कीर्तिनन्दस्य सहकुटुम्बानां कुलगोत्रस्य श्रीनिवासनन्दस्य श्रीधानन्दस्य वरुणतेनन्दस्य मल्लेशनन्दस्य पद्मावतीनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकानन्दस्य महेश्वरनन्दस्य अच्युतनन्दस्य आरुष्णन्दस्य सहकुटुम्बानां चरुकुलवर्गस्य नरसिंहारेड्डिनन्दस्य उमारणनन्दस्य निखिलरेड्डिनन्दस्य नितीशरेड्डिनन्दस्य सहकुटुम्बानां सूर्यवर्गस्य विश्वनाथ प्रतापेनन्दस्य सदनानन्दस्य श्रेयांशनन्दस्य नितीक्षानन्दस्य सहकुटुम्बानां पशुपनेटिगोत्रस्य अशोककुमारनन्दस्य शरदानन्दस्य हरीशनन्दस्य विक्टोरियानन्दस्य दियानन्दस्य स्निग्धानन्दस्य सहकुटुम्बानां पाण्डवलोकपुत्रस्य बालकृष्णानन्दस्य मंजुलानन्दस्य नीरजानन्दस्य तेजस्वीनन्दस्य मेधस्वीनन्दस्य देवांशनन्दस्य सहकुटुम्बानां बडैगरश्वतस्य सत्यवतीदेवनन्दस्य फणिकुमारनन्दस्य श्रीगौरनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थसारथीनन्दस्य रम्यश्वेतानन्दस्य श्रीरामनन्दस्य सहकुटुम्बानां तूगर्रगोत्रस्य दयानन्दयादवनन्दस्य वरलक्ष्मीनन्दस्य वाणीचन्द्रनन्दस्य नागराजनन्दस्य सहकुटुम्बानां पूर्णमालगोत्रस्य रोशनन्दस्य इंदूनन्दस्य अक्षितानन्दस्य निष्ठानन्दस्य सहकुटुम्बानां कन्नुकुलगोत्रस्य साई किरणनन्दस्य प्रतिभानन्दस्य षण्मुखानन्दानन्दस्य सहकुटुम्बानां पौषमलदशोदस्य साई बाबानन्दस्य विजयपद्मानन्दस्य ऐश्वर्यानन्दस्य हेमानन्दस्य किशोरनन्दस्य सहकुटुम्बानां रेड्डिनगोत्रस्य अमितरेड्डिनन्दस्य रम्यानन्दस्य हंसिकानन्दस्य सहकुटुम्बानामानन्दगोत्रस्य राजलिङ्गन्नन्दस्य चन्द्रकलानन्दस्य
संगीतानंदस्य नवीनंदस्य स्वप्नानंदस्य हरिशरणंदस्य वरुणंदस्य विश्वादित्यानंदस्य श्रीमन्नारायणानंदस्य सहकुटुम्बानां बालकैगोत्रस्य पूजयानंदस्य सावित्रीनंदस्य नागवैष्णवीनंदस्य सिन्धूनंदस्य दध्यन्नंदस्य सहकुटुम्बानां यम्पालगोत्रस्य जगदीश्वररेड्डिनंदस्य राधिकानंदस्य पवित्रनंदस्य सहस्रनंदस्य सहकुटुम्बानां जयनगरगोत्रस्य सीतारामारणंदस्य माधुरीनंदस्य नागसुरचैतन्यानंदस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य राहुलनंदस्य परमेश्वरीनंदस्य निशितानंदस्य निशितानंदस्य नागेशनंदस्य पूर्णिमानंदस्य सहकुटुम्बानां चिट्टिबालगोत्रस्य वेङ्कटनागसुरेशनंदस्य प्रभादेवीनंदस्य साई श्यामलानंदस्य लक्ष्मीलास्यानंदस्य सहकुटुम्बानां बळिपालगोत्रस्य मणिकण्ठानंदस्य साई तेजानंदस्य आदित्यानंदस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य रामकृष्णगौडनंदस्य अन्नपूर्णानंदस्य दशानंदस्य स्नेहानंदस्य वेङ्कटनंदस्य सहकुटुम्बानां धामेर्लगोत्रस्य रमणानंदस्य लक्ष्मीनंदस्य सहकुटुम्बानां भुवनस्य गोत्रस्य वंशीकृष्णानंदस्य हिमजानंदस्य सहकुटुम्बानां मूरकलगोत्रस्य कृष्णानंदस्य रजनीकुमारानंदस्य साईकुमारानंदस्य साई वैष्णवीनंदस्य सुब्रह्मण्यनंदस्य राजलक्ष्मीनंदस्य सहकुटुम्बानां पशुकुलगोत्रस्य विश्वानंदस्य स्वरूपानंदस्य प्रेमनंदस्य स्वप्नानंदस्य नागचंद्रनंदस्य नितन्नंदस्य सहकुटुम्बानंदस्य शंकरनंदस्य शोभाराणीनंदस्य शिवकुमारनंदस्य राधिकानंदस्य गायत्रीनंदस्य महेशनंदस्य श्रीयानंदस्य सहकुटुम्बानां पशुपुनीलगोत्रस्य नरसिंहरानंदस्य लतेश्वरीनंदस्य नागश्रीनंदस्य सूर्यश्रीनंदस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचार्यनंदस्य श्रीयदानंदस्य कृष्णानंदस्य बालाजी वेङ्कटनंदस्य सहकुटुम्बानां भूषलगोत्रस्य नरसिंहानंदस्य विजयलक्ष्मीनंदस्य चन्द्रशेखरनंदस्य लतानंदस्य गीतश्रीनंदस्य राधुनंदस्य चन्द्रहासीनंदस्य सहकुटुम्बानां हरिशंकरनंदस्य हारिकानंदस्य नैतिकनंदस्य मधुमसीनंदस्य सहकुटुम्बानां मादल्लगोत्रस्य भास्करनंदस्य लक्ष्मीनंदस्य नीरजनंदस्य द्वेषनंदस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनंदस्य उमानंदस्य साईप्रीतरेड्डिनंदस्य सहकुटुम्बानां नेर्कनोलगोत्रस्य शरत्चन्द्ररेड्डिनंदस्य सुप्रियानंदस्य भगवान् रेड्डिनंदस्य शोभानंदस्य सहकुटुम्बानां कुर्तनोलगोत्रस्य हर्षवर्धनरेड्डिनंदस्य मनीषानंदस्य नरसिंहरेड्डिनंदस्य इनुमतीनंदस्य सहकुटुम्बानां बुधनकुलगोत्रस्य वरप्रसन्नंदस्य नागराण्यनंदस्य विकासनंदस्य विनयनंदस्य सहकुटुम्बानां मूलकुलगोत्रस्य नवीन कुमारनंदस्य निकितानंदस्य सहकुटुम्बानां चन्द्रबालगोत्रस्य हरिप्रसादरेड्डिनंदस्य ज्योतिनंदस्य जितेन्द्रप्रसादरेड्डिनंदस्य विवेकप्रसादरेड्डिनंदस्य सहकुटुम्बानां नागलगोत्रस्य भानुमूर्तिनंदस्य श्रवणनक्षत्र पुष्परत्नंदस्य हस्तनक्षत्र रविकुमारनंदस्य स्वातिनक्षत्र सहकुटुम्बानां नागेश्वरगोत्रस्य मोहनदानंदस्य अनुराधानंदस्य कृत्तिकानक्षत्र साईकृत्तिकानंदस्य हस्तनक्षत्र सहकुटुम्बानां महिपालगोत्रस्य वेङ्कटरामಯ್यानंदस्य ज्येष्ठनक्षत्र कल्याणनंदस्य पुनर्वसुनक्षत्र सहकुटुम्बानां नागेश्वरगोत्रस्य हर्षानंदस्य कृत्तिकानक्षत्र श्रेयश्रीनंदस्य ज्येष्ठनक्षत्र मायरानंदस्य हस्तानक्षत्र सहकुटुम्बानां पशुपलेटगोत्रस्य साईनाथनंदस्य माधवेनंदस्य साई स्वानंदस्य साई श्रीयानंदस्य सहकुटुम्बानां भारतवर्गोत्रस्य रतन बालनंदस्य संध्या राणीनंदस्य ऐश्वर्यानंदस्य हर्षितानंदस्य कार्तिकेयराजनंदस्य सहकुटुम्बानां बाष्पन्दब्रह्मशोत्रस्य नागराजनंदस्य श्रीलतानंदस्य शिवकुमारनंदस्य आकाङ्क्षानंदस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयराम गौडनंदस्य राणीनंदस्य अरुण कुमारनंदस्य निकितानंदस्य हर्षवर्धनंदस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहगौडनंदस्य माधवनंदस्य आश्रयानंदस्य क्रियानंदस्य सहकुटुम्बानां विष्णुगोत्रस्य विदुर्राजनंदस्य ज्योतिराणी पुष्पानंदस्य सहकुटुम्बानां महाराष्ट्रगोत्रस्य वेङ्कटसत्यनारायणनंदस्य श्रीलतानंदस्य जयसाई देविकानंदस्य सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनंदस्य जयकुमारनंदस्य मृगशिरनक्षत्र हरदनंदस्य विशाखनक्षत्र आर्द्रानंदस्य ज्येष्ठनक्षत्र अजिनंदस्य मकानक्षत्र सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगौनंदस्य काव्यानंदस्य प्रणवीनंदस्य विश्वस्यनंदस्य
పంతులు తీసుకోపోయండి అమ్మా ఇవాళ సహకుటుంబానం పంతులేనా తీసుకోపోయండి జుడిగారి గోత్రస్య రజనీకానందస్య ఇవాళ యాచీకండి పూర్ణానందస్య సాయిశ్వరానందస్య మంగళనందస్య పంతులు దా మీద ఆయన ఇలా ఉండవండి శ్రీవర్షానందస్య సహకుటుంబానం అరుట్లగస్య హనుమంతరానందస్య లక్ష్మీనందస్య పార్థానందస్య స్వాతినందస్య రుక్మిణానందస్య ఆదిత్యానందస్య సహకుటుంబానం సనాతనగోత్రస్య రఘుచరణందస్య లావణ్యనందస్య దీపక్నందస్య పవన్నందస్య చంద్రచరణందస్య లోకశ్రీనందస్య అరుణానందస్య వెన్ననందస్య శ్రీయమ్మానందస్య సహకుటుంబానం చెరుకునల్వదస్య వెంకటరెడ్డినందస్య వరదానందస్య వినయరెడ్డినందస్య వికాసరెడ్డినందస్య సహకుటుంబానం పునుగునల్వదస్య కోటేశ్వరానందస్య శేషకుమార్నందస్య వెంకటసాయినందస్య హరిషతానందస్య సహకుటుంబానం पैठीनगोत्रस्य सन्तोषकुमारनन्दस्य जाह्नवीनन्दस्य सम्पत्कुमारनन्दस्य प्रियङ्कानन्दस्य देवीनन्दस्य अश्विनीनक्षत्रः ताराबाईनन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य संध्याराणीनन्दस्य रवीनन्दस्य भास्करनन्दस्य सहकुटुम्बानां मरवेल्लिगोत्रस्य मुरळीमनोहरनन्दस्य प्रेमलतानन्दस्य नवीनन्दस्य कीर्तिनन्दस्य समर्थनन्दस्य विख्यातनन्दस्य सहकुटुम्बानां बेण्डिगुलगोत्रस्य अनूपनन्दस्य प्रियङ्कानन्दस्य सहकुटुम्बानां मीनाकुलगोत्रस्य रामनन्दस्य राणीनन्दस्य सहकुटुम्बानां मौद्गल्यगोत्रस्य शेषगिरिनन्दस्य ज्योतिनन्दस्य भामतीनन्दस्य सहकुटुम्बानां वसिष्ठगोत्रस्य वेङ्कटरामकृष्णनन्दस्य जानकीनन्दस्य रामराजनन्दस्य शशिनन्दस्य अभिनवनन्दस्य प्रियानन्दस्य सहकुटुम्बानां कौशलगोत्रस्य संदीप बजाजनन्दस्य सोनिया बजाजनन्दस्य मंजरी बजाजनन्दस्य सुनीति बजाजनन्दस्य सहकुटुम्बानां शिवगोत्रस्य तुलसीबाबनन्दस्य लक्ष्मीबाईनन्दस्य नरेश्वरनन्दस्य सुरेखानन्दस्य गीतानन्दस्य सङ्गीतनन्दस्य आश्लेषनक्षत्रः सान्वीनन्दस्य सहकुटुम्बानां मरीतरशिवगोत्रस्य संजनानन्दस्य उत्तराषाढनक्षत्रः सहकुटुम्बानां गौतमशिवगोत्रस्य मन्दिरानन्दस्य इन्द्रदेवीनन्दस्य देवनन्दस्य साई आदित्यानन्दस्य लक्ष्मी अलयक्यानन्दस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वरानन्दस्य सत्यवतीनन्दस्य गान्धीनन्दस्य नितिकुमारनन्दस्य नितिश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेश्वरनन्दस्य मञ्जुलानन्दस्य लक्ष्मीप्रसन्नानन्दस्य सहकुटुम्बानां पैडिपालगोत्रस्य यादयानन्दस्य स्वप्नप्रियानन्दस्य श्रीहितानन्दस्य श्रीकृतनन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वीरवेङ्कटवरप्रसादनन्दस्य नगजगदीश्वरीनन्दस्य लावण्यानन्दस्य सत्यवतीनन्दस्य चरणनन्दस्य ऋत्विकानन्दस्य सहकुटुम्बानां विपरीतगोत्रस्य मुरलीमोहनन्दस्य सौम्यश्रीनन्दस्य अरवनन्दनन्दस्य आरोहीनन्दस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य श्यामप्रसादनन्दस्य देविकानन्दस्य एवीएस्आर्कीर्तिजनन्दस्य सौम्यानन्दस्य सहकुटुम्बानां विपरीतगोत्रस्य किशनरावनन्दस्य वीरकुमारनन्दस्य सहकुटुम्बानां विपरीतगोत्रस्य नागवेङ्कटसञ्जीवनन्दस्य मोनिकानन्दस्य गान्धीनन्दस्य वेङ्कटरानन्दस्य श्यामलानन्दस्य सहकुटुम्बानां नागेन्द्र महाशोधस्य रञ्जितकुमारनन्दस्य मनीषानन्दस्य रेणुकानन्दस्य धीर्नन्दस्य ध्रुवनन्दस्य गौतमनन्दस्य सहकुटुम्बानां दामगोत्रस्य ओंकृष्णनन्दस्य मल्लय्यनन्दस्य नागवनन्दस्य सहकुटुम्बानां पशुपतिनन्दस्य सुब्बारानन्दस्य वेङ्कटरत्नानन्दस्य शिवप्रसादनन्दस्य स्वातिनन्दस्य सौरचेतनन्दस्य सुधाराणीनन्दस्य श्रीवैष्णवनन्दस्य सहकुटुम्बानां गौतमगोत्रस्य मणिकुमारनन्दस्य सौजन्यानन्दस्य वेङ्कटनागरितेशानन्दस्य सहकुटुम्बानां भारतोदयगोत्रस्य मणिलानन्दस्य केशवानन्दस्य वेङ्कटश्रीकानन्दस्य सहकुटुम्बानां भारतीयगोत्रस्य राजशेखरनन्दस्य आश्रितानन्दस्य
सम्यक् गदनन्दस्य अग्निगदनं सहकुटुम्बनचन्दीश्वरभद्रस्य रमेशनन्दस्य दाक्षायणन्दस्य पुष्पानन्दस्य इन्द्रमणीशनन्दस्य सहकुटुम्बनायकपुनगतिरभद्रस्य महेशनन्दस्य लावण्यनन्दस्य साईकृष्णनन्दस्य वर्षितनन्दस्य सहकुटुम्बानां जानपरवर्तस्य रवीन्द्रनन्दस्य विजयरश्मिनन्दस्य रक्षितानन्दस्य सरस्वतीनन्दस्य सहकुटुम्बानन्दस्य बालाजनन्दस्य रजितानन्दस्य रक्षितानन्दस्य गायत्रीनन्दस्य सहकुटुम्बानन्दस्य किरणकुमारनन्दस्य कल्याणन्दस्य वर्षितनन्दस्य विनीतनन्दस्य सहकुटुम्बानामजलवदस्य अन्दीपकुमारनन्दस्य प्रियङ्कानन्दस्य सहकुटुम्बानामातिरजवदस्य वेङ्कटगोपालकृष्णनन्दस्य नागबलसरस्वतीनन्दस्य अच्युतराम सुब्बानन्दस्य सहकुटुम्बानन्दार्गेश्वरस्य रामारायणन्दस्य मावतीनन्दस्य सुरेशनन्दस्य अर्चनानन्दस्य श्रीनिधिनन्दस्य हरेशनन्दस्य स्वातिनन्दस्य अनस्विनन्दस्य रञ्जनन्दस्य दिनेशनन्दस्य सहकुटुम्बानन्दकुलपदस्य शिवप्रकाशगुप्तनन्दस्य शिवतानन्दस्य नागेश्वरानन्दस्य सहकुटुम्बानन्दस्य सिद्धिरामनन्दस्य नारायणनन्दस्य सुधीर्नन्दस्य पल्लवीनन्दस्य सहकुटुम्बानां बैटिपालवदस्य वीर वेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य दुर्गाप्रसादनन्दस्य वेङ्कटसेदनन्दस्य सहकुटुम्बानां कौण्डिन्यवदस्य मोहनगौडनन्दस्य अन्नपूर्णानन्दस्य साईश्रुतिनन्दस्य आश्रीनन्दस्य श्यामलादेवनन्दस्य सहकुटुम्बानां बालहेगोत्रस्य सोमय्यानन्दस्य रूपादेवनन्दस्य शरणानन्दस्य सहकुटुम्बानां देवी पशुदेवता पूजां च करिष्ये ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमस्ते महादेवे च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आत्मनीयं समर्पयामि शुद्धोदकस्नानं शुद्ध आत्मनीयं समर्पयामि मन्त्रेमात्रिनमः वस्त्रेकं समर्पयामि वस्त्राद्य पुष्पान् समर्पयामि मन्त्रेमात्रिनमः गन्धं गन्धद्वारा अनुराधृशानचतुष्टाङ्गरेष्णीः मीसरेतरभूतानां तामिहोपह्वये श्रियं दिव्यस्य चिन्नं समर्पयामि आयने देवरायणे दोर्वारोहन्तुष्पिणीः राष्ट्रपुण्डितं समुद्रस्वहाम्यं श्रीमात्रिनमः यज्ञोविदातं अखिलं समर्पयामि श्रीमात्रिनमः पुष्पान् समर्पयामि श्रीमात्रिनमः नानाविधापरिमलपत्र पुष्पपूजां कुमार्चनं करिष्ये ओम प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूते नमः सुरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः श्रेयाय नमः स्वाहाय नमः सदाय नमः सुदाय नमः धन्याय नमः हिरण्मयाय नमः लक्ष्म्याय नमः नित्यपुष्टाय नमः आदित्याय नमः आदित्याय नमः आदित्याय नमः दीप्ताय नमः वसुदाय नमः वसुदाय नमः कमलाय नमः कान्ताय नमः कामाक्षाय नमः क्रोधाय नमः गणिताय नमः बुद्धाय नमः सौखाय नमः हरिवल्लभाय नमः मृताय नमः दीप्ताय तुष्टाय नमः दारिद्र्य नाशिन्याय नमः प्रियवश्करणाय नमः ध्यानाय शुक्लमाल्यामराय नमः ये नमः भास्कराय नमः बिल्वनिलयमरारोहिण्ये स्पिन्ने वसुन्धरमुदारण्यं हरण्यं हेमान् ददानि गते नमः सिद्धये नमः श्रीणसौम्यं नभवे स्मृतानन्दं वरलक्ष्मी मधुप्रदं हिरण्य प्राकारे नमः समुद्रधनयाञ्जया मङ्गलादेव्यां विष्णुवाक्यं सरस्वताय नमः नारायण वासुदेवाय नमः दयानन्दे नमः सर्वभद्रवारण्ये नमः दुर्गाय नमः महाकाल्याय नमः ब्रह्म विष्णुदेवात्मिकाय नमः श्रीकालानन्दं वन्दाय नमः भुवनेश्वरे नमः ओम हिरण्यवर्णामरिणीं सुवर्णरजस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहतां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विद्यायङ्गामः सम्पुरुषाणम् अश्वपूर्वाङ्गरमध्यामस्तिनादप्रबोधे यं देवीं मन्मये श्रीर्मादेवी दशदां कांसोऽस्मितां हिरण्यप्रागारामार्द्रान्दोलन्तीं गुप्तां दर्पयन्तीं पद्मेशितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासामि तथा चलन्तीन्द्रियं लोके देवदुष्टामुदारां तां पद्मिनीमेन्द्रणमहं प्रपद्ये लक्ष्मीर्मेणश्च तां वृणे आदित्यवर्णे तपसवति जातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः वैतमानन्दे पदकः कीर्तिष्टमननाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृत्तिं ददातु मे युक्तिपादामरान् ज्येष्ठामलक्ष्मीर्नादयाम्यहम् अबोधमदमुद्यन्त सर्वान् निर्नुदमे गृहात् गन्धद्वारान्दरादृशान् नित्यपुष्टाङ्गरेशनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्
श्रीर्मे वदतु अलक्ष्मीर्मे नश्यतु मनसक्कममनकोतिं वदसत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीयतान्वितः कर्दमेन प्रजा भूता मयिदं भव कर्दमा इयं वासे मे कुले मातरं बद्धमालिनीम् आवश्यन्तु सिद्धानि चित्रीतवसने गृहे देवीं मातरन्द्रियं वासे मे कुले आद्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां विरन्मयीं लक्ष्मीं जातवेदं मावः आद्रां यक्करिणीं निष्टिं पिङ्गलां बद्धमालिनीं चन्द्रां विरन्मयीं लक्ष्मीं जातवेदं मावः तां महावः जातवेदो लक्ष्मीमर्वगामिनीं यस्यां विरन्यं विन्देयं कामः सम्पुरुषानहं यश्रुतिप्रियलो भूत्वा भूयाराज्यमन्नहम् भूयाराज्यमन्नहं यस्पञ्चदशश्रीराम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 
ప్లేట్ వెళ్ళి स्वयं देवी पद्माक्षी पद्माक्षी सौख्यं नवाम्यहम् अस्मदायि च गोदायि धनदायि महाधने धनं मे दुषतां देवी सर्वकामादनिधये पुत्रपौत्रधनन्धान्यं मस्तस्वदाविघोरं प्रजानां भवतिमानां लक्ष्मीमीदानां सूर्यावां देवेश्वरीं सूर्याग्निधर्वां श्रीमहालक्ष्मीपास्महे धनमग्निर्धनं वायुधनं सूर्यधनं वधो धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तुते वैनतेय सोमं विवदरुद्रः सोमन्दनस्य सोमिनोमश्चिमदात सोमिने न क्रोधो न च मात्सर्यं न लोभो न सुभामतिः भवन्त्युतपुण्यानां भक्तानां श्रीसूक्तञ्जपेत्तदा वरचन्द्रते विवावर्दिवो प्रस्य विद्युतः रोहं कृते सर्वबीजान्यवब्रह्मद्विजोदये पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादबद्धं मयि जनिदत्सां यादा पद्मादनस्ता विपुलकलिदली पद्मभद्रायताक्षी गम्भीरावर्तना विस्तनाभरणमिता शुभ्रवस्त्रोत्तरीयां लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगदितैः स्नापिता हेमकुम्भैः नित्यं च पद्मास्तामं वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रलाय श्रीयन्तीरङ्गदामेश्वरीं दासीकूलनमस्देवानितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाखिलद्रम्येन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बेन्दरधितां वन्दे कुन्दप्रियां सिद्धलक्ष्मीं मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपनसमपीतिमुद्राङ्गरेर्वहन्तीं कमलासनस्तां बालासुकोटिप्रतिपादनेत्रां वरेहमम्बां जगदीश्वर्यन्तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते महादेवे च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् जातवेदसे स नवामसोमराति यतो निदहाति वेदः अनः परजति दुर्गाणि विश्वानागे वसन्तु दुरितात्यग्निहेतामग्निवर्णां सवदाज्जलन्तीं वैरोचनीं कर्मफले चतुष्टां दुर्गां देवी कुन्दरणमहं प्रपद्ये शतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मात् स्वस्ति दुर्गाणि विश्वान् ओश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय दय्योः विश्वाणो दुर्गः जातवेदास्मिन् दन्ननावादुरेदादिवरिः अग्ने अत्रिमन्मनदा गृणानो अस्माकं भूत्वपिता तनूनां कृतनादिदगुं सहमानमुग्नमग्रिमुग्नगुं मुग्रमग्रिगुं हवेम परमातिरस्तात् ननः परजति दुर्गाणि विश्वान् श्यामद्देवो अरिदुरिदात्यग्निः रत्नोशिखमेद्यो अध्वरेषु दाचहोत नव्यच्छदच्छि स्वाञ्चाग्नेतरमं विप्रियस्व नव्यञ्जसोपगमाय दस्व गोभिर्दुष्टमय्यो निषत्कन्दरेन्द्रवृत्तो अनुदन्दरे महागस्य पृष्ठमहितं वदानो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ केशवाय नमः
नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः ब्रह्मणे नमः ओम श्रीमात्रे नमः नानाविध परिमल पत्र पुष्प पूजा कुंकुमार्चनं समर्पयामि श्रीमात्रे नमः नानाविध परिमल पत्र पुष्प पूजा कुंकुमार्चनं समर्पयामि धूपम् ग्रापयामि साक्षात् दीपं दर्शयामि नैवेद्यम् नैवेद्यं भूर्भुवस्वः भूर्श्रेण्यम् अर्घ्यदर्शनं सत्यं सत्यनर्पयामि श्रीमात्रे ताम्बूलादि पुष्पाशनं श्रीमात्रे महामन्त्र नीराजनम् कामेश्वरो वै ईश्वरनाय वैश्वराय महाराजाय महान्द्रब्रह्मा उन्दत्सर्वं सुमतिः हम मेघनाथ संहितार संहिता सर्वं प्रजापति
ऋताभावोज्योतिरसमृतं ब्रह्माभूर्भुवस्सरं नारायण विद्महे वरुणदेवाय तन्नो विष्णु प्रचोदयात् आदौ महादेवी विद्महे विष्णुपतिं तन्नो लक्ष्मी प्रचोदयात् आदौ कार्त्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मादिब्रह्मणोदर्मां ब्रह्म शिवमे अस्तुदा शिवं वेदसमानसिद्धिं मन्त्रपुष्पं समर्पयामि प्रदक्षिणं ध्यानिकाञ्च पापानि जन्मान्तरगानि च तान्नां लक्ष्मी दक्षिणं पदे पदे वां ब्रह्म भावात्तव सिंह त्राहिमा व्यादेवासन् आयुर्वचनानि नास्ति कमेन तस्मात् कर्म नखिलकृष्ण याव इति वद प्रदक्षिणस्कार शास्त्राङ्ग नमस्कार अर्पणस्कार पूजा समर्पयामि मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजनं यादेव परिपूर्णस्य देवानां षोडशोपचार पूजां कुमारं समर्पयामि